भविष्यते पुनर्दनम् असौ मया हता शत्रु हनिषे चापरानपि ईश्वरोऽहम् अहं भोगी सिद्धोऽहं बलवान् सुखी कर्म कर्तुम् यहारसि
संपद त्रिपासुर संपद निपातयो कुंडो आकरा राजसा ज्येष्ठा दुःखशोक
शोकामय प्रदाह गतरसम भूति पारुष्यतम चलते उच्चिष्टामि उच्चिष्टमपि चामेत्यम उच्चिष्टमपि चामेत्यम भोजनं तामसप्रियम् भोजनं तामसप्रियम् अपलाकांक्षितं कांक्षभिर्यो योगो यज्ञ अपलाकांक्षितं विधि दृष्टो यज्यते इज्यते भरतश्रेष्ठ तं यज्ञं विद्धिराजसम् मन्त्रहीनमदक्षिणं श्रद्धाविरहितं यज्ञं तामसं परिचक्षते देवद्विजगुरुप्राज्ञा भोजनं शौचमार्जवम् ब्रह्मचर्यमहिंसा च शारीरं तप उच्यते अनुद्वेगकरं वाक्यं सत्यं प्रियहितं चयत् स्वाध्यायाभ्यासनं चैव वाङ्मयं तप उच्यते मनःप्रसादसौम्यत्वं मौनमात्मा विनिग्रहः भावसंशुद्धिरित्येतत् तपो मानस उच्यते श्रद्धया परया तप्तम् तपस्त्रिविधं नरैः अपलाकांक्षिभिः युक्तैः सात्विकं परिचक्षते सत्कारमाना पूजार्थं तपोदम्भेन चैव यत् क्रियते प्रोक्तं राजसं चलमध्रुवं मूढग्राहेण मात्मनो मूढग्राहेण परस्तोस्तदनार्थं वा परस्तोस्तदनार्थं वा तत्तामसमुदाहृतं तत्तामसमुदाहृतं दातव्यमिति यद्धानं दातव्यमिति यद्धानं दीयते नुपकारिणे दीयते नुपकारिणे देशे काले च पात्रे च तद्दानं सात्विकं स्मृतम् यत्तत् प्रत्युपकारार्थं यत्तु प्रत्युपकारार्थं फलमुद्दिश्य वा पुनः फलमुद्दिश्य वा पुनः दीयते च परिक्लिष्टम् परिकृष्टं तद्दानं राजसं स्मृतम् अदेशकाले यद्दानम् अपात्रेभ्यश्च दीयते अपात्रेभ्यश्च
अवश्यदीयते असत्कृतम अवज्ञातम असत्कृतम अवज्ञातम तद्दाम समुदाहुतम तद्दाम समुदाहुतम ओम तत्सति निर्देशो ओम तत्सति निर्देशो ब्रह्मणस्ति निदास्तुता ब्रह्मणस्ति निदास्तुता ब्रह्मणास्तेन वेदेश्च ब्रह्मणास्तेन वेदाश्च यज्ञाश्च विहिता पुरा यज्ञाश्च विहिता पुरा तस्मादोदिति युक्तात् प्रवर्तन्ते विधानोक्ताः सततं ब्रह्मवादिनां तदित्यनाभिसन्धाय तदित्यनाभिसन्धाय फलं यज्ञतपक्रियाः दानक्रियाश्च विविधाः दानक्रियाश्च विविधाः क्रियन्ते मोक्षकाङ्क्षिभिः क्रियन्ते मोक्षकाङ्क्षिभिः सद्भावे साधुभावे च सद्भावे साधुभावे च सदित्येतत् प्रयुज्यते सदित्येतत् प्रयुज्यते प्रश्नते कर्मणि तथा प्रश्नते कर्मणि तथा सच्छब्दपात्रयुज्यते सच्छब्दपात्रयुज्यते यज्ञे तपसि दाने च यज्ञे तपसि दाने च स्थिति सा सदिति स्थिति सदसि ते चोन्यते चोद्यते स्थिति सदति चोद्यते कर्म चैव तदर्ति तदर्तीयम् कर्म चैव तदर्तीयम् सदित्येवाभिधीयते सदित्येवाभिधीयते अश्रद्धया हुतं दत्तम् अश्रद्धया हुतं दत्तम् तपस्तप्तं कृतं च यत् तपस्तप्तं कृतं च यत् असदित्युच्यते पार्थ असदित्युच्यते पार्थ न च तर्पेत्यनो इहा न च तर्पेत्यनो इहा ॐ तत्सदिति श्रीमद्भगवद्गीतासुपनिषत्सु श्रीमद्भगवद्गीतासुपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे योगशास्त्रे श्रीकृष्णार्जुनसंवादे श्रीकृष्णार्जुनसंवादे श्रद्धात्रयं भागयोगो नाम सप्तदशोऽध्यायः श्रीकृष्णार्पणमस्तु श्रीकृष्णार्पणमस्तु हरे कृष्ण हरे कृष्ण हरे कृष्ण हरे कृष्ण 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 हरे हरे कृष्ण कृष्ण हरे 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 राम हरे राम हरे राम हरे राम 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 हरे हरे राम राम अथ अष्टदशोऽध्यायः अर्जुन उवाच सन्न्यासस्य महाबाहो त्वमिच्छामि वेदितुम् त्यागस्य च ऋषिकेश पृथक्केशी निषोदन श्रीभगवान्वाच काम्यानां कर्मणां न्यासं सन्न्यासं कवयो विदुः सर्वकर्मफलत्यागं बाहुस्त्यागं विचक्षणाः त्याज्यं दोषवदित्येके कर्म प्राहुर्मनीषिणाः यज्ञदानतपः कर्म न त्याज्यमिति चापरे निश्चयं शृणु मे तत्र
भरत सत्तमान जागे भरत सत्तमान जागो हि पुरुष व्याघ्र जागो हि पुरुष व्याघ्र त्रिविधः संप्रतीतिति त्रिविधः संप्रतीतिः यज्ञ दान तपः कर्म यज्ञ दान तपः कर्म त्याज्यं कार्यमेव वर्तते त्याज्यं कार्यमेव यज्ञो दानं तपश्चैव यज्ञो दानं तपश्चैव पावनानि मनीषिणां पावनानि मनीषिणां एतान्यपि तु कर्माणि एतान्यपि तु कर्माणि संगं त्यक्त्वा फलानि च संगं त्यक्त्वा फलानि च कर्तव्यानि इति मे पार्थ कर्तव्यानि इति मे पार्थ निश्चितं मतमुत्तमम् नियतस्य तु संन्यासः कर्मणो नोपपद्यते मोहात्तस्य परित्यागः तामसः परिकीर्तितः दुःखमित्येव यत्कर्म भयात्यजेत् सकृत्वा राजसंत्यागम् नैव त्यागफलं लभेत् कार्यमित्येव यत्कर्म नियतं क्रियते अर्जुन संगत्यक्त्वा फलं चैव सत्यागः सात्विको मतः न द्वेष्य कुशलं कर्म कुशलेनानुसज्जते त्यागी सत्त्वसमाविष्टो मेधावी छिन्न संशयः नहि देहभृता शक्यम् त्यक्तुं कर्माण्यशेषतः यस्तु कर्मफलत्यागी स त्यागीत्यभिधीयते अनिष्टमिष्टं विश्वं च त्रिविधं कर्मणा फलम् भवत्यत्यागिना प्रेत्य न तु संन्यासिनां क्वचित् पच्यैतानि महाबाहो कारणानि निबोधने सांख्ये कृतान्ति प्रोक्तानि सिद्धये सर्वकर्मणा अधिष्ठानं तथा कर्ता करणं च पृथग्विधम् विविधाश्च पृथक्चेष्टा पञ्चमम् शरीरावान्मनोभिर्य कर्म प्रारभते नर न्यायं वा विपरीतं वा पञ्चैते तस्य हेतवः तत्रैवं सति कर्तारम् आत्मानं केवलं तु यः पश्यैतकृतिबुद्धित्वान् न स पश्यन्ति दुर्मतिः यस्य नाहं कृतो भावो बुद्धिर्यस्य न लिप्यते हत्वापि स इमां लोकान् नहन्ति न निबध्यते ज्ञानं ज्ञेयं परिज्ञाता त्रिविधा कर्मचोदना कर्णं कर्म कर्तेति
विविधः कर्मसङ्गः ज्ञानं कर्म च कर्ता च गुणभेदतः रोच्यते गुणसङ्ख्यानि यतावत् श्रुणुताम्यपि सर्वभूतेषु येनैकम् भावमव्ययमीक्षते अविभक्तं विभक्तेषु ज्ञानं विद्धि सात्विकम् पृथक्त्वेन तु यज्ज्ञानम् नानाभावान् पृथक्विधान् वेत्ति सर्वेषु भूतेषु तज्ज्ञानं विद्धि राजसम् यत्तु कृत्स्नपदम् एकस्मिन् कार्ये सत्तम् महेतुकम् अतत्त्वार्थवदल्पम् च तत्तामः समुदारकम् नियतम् सङ्गरहितम् रागद्वेष्टकृत् रागद्वेष्टतः कृतम् अफलप्रेक्षुना कर्म यत्तत्सात्विकमुच्यते यत्तु कामेक्षुना कर्म साहङ्कारेण वा पुनः क्रियते बहुलायासम् तद्राजः समुदारतम् अनुबन्धं क्षयं हिंसानपेक्ष च पौरुषम् मोहादारभ्यते कर्म यत्तत्तामसामुच्यते मुक्तसङ्गोऽहमवादी भृत्युत्साहसमन्वितः सिद्ध्यसिद्ध्योर्निर्विकारः कर्ता सात्विक उच्यते रागी कर्मफलप्रेक्षो वृद्धो हिंसात्मको शुचिः हर्षशोकान्वितः कर्ता राजसः परिकीर्तितः आयुक्तः प्राकृतः स्तब्धः शतो नैष्कृतिकोलसः विषादी दीर्घसूत्री च कर्ता तामस उच्यते बुद्धेर्भेदं हृदेश्चैव गुणस्त्रिविधं शृणु प्रोच्यमानविशेषेण पृथक्त्वेन धनञ्जय प्रवृत्तिं च निवृत्तिं च कार्याकार्ये भयाभये बन्धं मोक्षं च या वृत्ति बुद्धिः सा पार्थसात्विकी यया धर्मं अधर्मं च कार्यं चाकार्यमेव च अयथावत् प्रजानाति बुद्धिः सा पार्थराजसी अधर्मं धर्ममिति मन्यते तामसावृता सर्वार्थान् विपरीतांश्च
बुद्धि सापात तामसी धृत्या यया धारयते मनः प्राणेन्द्रियक्रियः योगेन व्यभिचारिण्यं धृतिः सापार्थ सात्विकी यया तु धर्मकामार्थां धृत्या धारयते जना प्रसंगेन फलाकांक्षी धृतिः सापार्थ राजसी यया स्वप्नं भयं शोकम् विषादं मदमेव च न विमुच्यति दुर्मेधा धृति सापार्थ तामसी सुखं त्विदानीं त्रिविधम् शृणु मे भरतर्षभ अभ्यासाद्रमते यत्र दुःखान्तं च निगच्छति यत्तदग्रे विषङ्ग परिणामेऽमृतोपमम् तत्सुखं सात्विकं प्रोक्तम् आत्मबुद्धि प्रसादजम् विषयेन्द्रिय संयोगा यत्तदग्रेऽमृतोपमम् परिणामे विषमेव तत्सुखं राजसंस्मृतम् यत्तग्रे चानुबन्धे च सुखं मोहनमात्मनः निद्रालस्य प्रमादोत्थम् तत्तामसम् उदारकम् न तदस्ति पृथिव्यां वा दिवि देवेषु वा पुनः सत्त्वं प्रकृतिजयमुक्तम् विदेभिः स्यात्त्रिभिर्गुणैः ब्राह्मणक्षत्रियाविशाम् शूद्राणां च परन्तप कर्माणि प्रविभक्तानि स्वभावप्रभवैर्गुणैः शमोदमस्तपः शौचम् शान्तिरार्जवमेव च ज्ञानं विज्ञानमास्तिक्यम् ब्रह्मकर्म स्वभावजम् शौर्यं तेजो धृतिर्दाक्ष्यम् युद्धे चाप्यपलायनम् दानमीश्वरभावश्च क्षत्रं कर्म स्वभावजम् कृषि गोरक्ष वाणिज्यम् वैश्यकर्म स्वभावजम् परिचर्यात्मकं कर्म शूद्रस्यापि स्वभावजम् स्वे स्वे कर्मण्यभिरतः संसिद्धिं लभते नरः स्वकर्मनिरतः सिद्धिम् यथा विन्दति पश्यनो यतः प्रवृत्तिर्भूतानां सर्वमिदं ततम्
स्वकर्मणा तमभ्यर्च्य सिद्धिं विन्दति मानवः श्रेयान् स्वधर्मो विगुणः परधर्मात् स्वनुष्ठितः स्वभावनियतं कर्म कुर्वन्नाप्नोति किल्विषम् सहजं कर्म कौन्तेय सदोषमपि न त्यजेत् सर्वारम्भा हि दोषेण भूमेनाग्निरिवावृतः असक्तबुद्धिः सर्वत्र जितास्मा विगतस्पृहः नैष्कर्म्यसिद्धिं परमान्